श्रीदक्षिणामूर्तये नमः श्रीपार्वत्युवाच देवदेवजगन्नाथ विश्वमूर्तिपरात्परा नमस्ते स्तुत्रयीनाथ परमानन्दकारका कवचं दक्षिणामूर्तेः कृपया वद मे प्रभो ईश्वर उवाच वक्ष्येऽहं देवदेवेशि दक्षिणामूर्तिमव्ययं कवचं सर्वपापघ्नं वेदान्तज्ञानगोचरम् अणिमादिमहासिद्धिविधानचतुरं शुभं वेदशास्त्रपुराणानि कवितातर्क एव च बहुधा दे विजायन्ते कवचस्य प्रभावतः ऋषिर्ब्रह्मा समुद्दिष्टः देवता दक्षिणा मूर्ति ही परमात्मा सदा शिवः बीजम् वेदादिकं चैव स्वाहा शक्तिरुदाहृता सर्वज्ञत्वेपि देवेशि विनीयोग प्रचक्षते ध्यायेत् ततो महादेवम् दक्षिणामूर्तिमीश्वरं शुद्धस्फटिकसङ्काशं झटामण्डलमण्डितम् अद्वन्द्वनेत्रम् अमलेन्दुकमलावतंसं अंसावलम्बितसमानजटाकलापम् आनीलकण्ठम् उपकण्ठमुनिप्रवीरम् अध्यापयन्तम् अवलोकयलोकनाधम् ओरो मे दक्षिणामूर्तिः अव्याक्फालं महेश्वरः दृशौ पातु महादेवः श्रवणे चन्द्रशेखरः कपोलौ पातु मे रुद्रः नासां पातु जगद्गुरुः मुखं गौरीपतिः पातु रसनां वेदरूपधृत् दशनां त्रिपुरध्वंसी च ओष्ठं पन्नगभूषणः अधरं पातु विश्वात्मा हनु पातु जगन्मयः चुबुकं देवदेवस्तु पातु कण्ठं जटाधरः स्कन्धौ मे पातु शुद्धात्मा करौ पातु यमान्तकः कुचाग्रं करमध्यं च नखरान् हृन्मे पशुपतिः पातु पार्श्वे परमपूरुषः मध्यमं पातु शर्वो मे नाभिं नारायणप्रियः कटिं पातु जगद्भर्ता सक्थिनी च कृत्तिवासा स्वयं गुह्यं ऊरू पातु पिनाकधृत् जानुनीत्र्यम्बकः पातु जङ्घे पातु सदा शिवः स्मरारिः पातु मे पादौ पातु सर्वाङ्गमीश्वरः इतीदं कवचं देवी परमानन्ददायकं ज्ञानवागर्धदं वीर्यं णिमादिविभूतिदम् आयुरारोग्यमैश्वर्यम् अपमृत्युभयापहं प्रातःकाले शुचिर्भूत्वा त्रिवारं सर्वदा जपेत् नित्यं पूजा समायुक्तः संवत्सरमतन्द्रितः जपेत्रिसन्ध्ययोर्विद्वान् वेदशास्त्रार्थपारगः गद्यपद्यैस्तथा चापि नाटका स्वयमेव हि निर्गच्छन्ति मुखाम्भोजात् सत्यमेतन्न संशयः శాంతి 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 మీ అందరికీ తెలుసు కదా మన సంగీత సాధనాంజలి ఛానల్ని విత్ గీతాంజలి ఛానల్ని పాటలు సంగీతం మన సనాతన భక్తి సంపద అంటే ఇష్టం ఉన్న ప్రతి ఒక్కరికి కూడా షేర్ చేయండి లైక్ చేయండి సబ్స్క్రైబ్ చేయండి బెల్ ఐకాన్ని క్లిక్ చేయండి తరువాత వీడియోలో మరొక మంచి పాటతో మళ్ళీ తిరిగి కలుసుకుందాం